रम्यन्ते स्वामीचरण। नरोवे रामसलाई इदानीं कुत्र सन्ति? अहं भवामि सम्पदा चित्रकूटे एव नैव चित्रकूटे अस्मि सम्पदा मम ध्वनिः न आयाति किम्? आयाति आयाति सम्यक्। परमन्ते चित्रकूटे अस्मि किञ्चित् नेट् काचित् बाधा भवति अस्तु जी परमन्ते नम्यन्ते किरण नरोवे श्रीचक्रस्य लेखनं, श्रीचक्रस्य माहात्म्यं, श्रीचक्रस्य विविधाः प्रयोगाः, नानाविधाः प्रयोगाः श्रीचक्रस्य और तेभ्यः लेखनप्रकारादिकम् अस्य विस्तरः ये तावता जातः। अस्य माहात्म्यं काम्यप्रयोगः, अन्यथा तु अस्य साक्षात् त्वं पदार्थशोधनेन मोक्षे विनियोगः वर्तते। किन्तु यदि कश्चित् अन्यत्र पुरुषार्थभागान्नपि अनया सम्पादयितुम् इच्छति, तस्य कृतेपि अन्यत् किमपि तेन नानुष्ठेयं, किन्तु श्रीचक्रार्चनम् और श्रीचक्रस्य लेखनादिभिः एव तेन निर्वाहकार्यं। यतो हि परम्परया तस्य प्रतिबन्धानां निवृत्तिपूर्वकं तस्य ज्ञाने मुख्ये योग्यता उत्पत्स्यते। रम्यन्ते स्वामीचरण। इदानीं मंत्रस्य उल्लेखः जातः। इदानीं मुद्राणां निरूपणं, तृतीये पटले मुद्राणां निरूपणं भविष्यति। देव्योवाच भगवत्स्त्रिपुरा मुद्रा सूचिता न प्रकाशिता, कथं विरजनं तासां क्रियते वद शंकर। ईश्वरोवाच शृणुदेवी प्रवक्ष्यामि, मुद्राः सर्वार्थसिद्धिदाः याभिर्विरिताभिस्तु सम्मुखा त्रिपुरा भवेत्। त्रिपुरा देव्याः मुद्रादि विरजनेन भगवत्याः उपस्थानं भवति। परिवर्त्य करौ स्पृष्टौ अंगुष्टौ कारयेत् समौ, अनामान्तर्गते कृत्वा तर्जन्यौ कुटिलाकृति कनिष्ठिके नियुञ्जीत निजस्थाने महेश्वरी त्रिखण्डेशा महामुद्रा त्रिपुरा आवाहन कर्मणि। तत्र अस्य त्रिपुरायाः आवाहनं ये चक्रार्चनं कुर्वन्ति तेभ्यः त्रिखण्डां मुद्रायाः अभ्यन्तरे पुष्पाणि संस्थाप्य तस्य उपरि पुष्पाणाम् उपरि स्वहृदयात् सुषुम्नानाड्या प्रवान् नाडीरन्ध्रेण देव्याः आवाहनं क्रियते। तत्र हकार सकार ककार लकार रकार ऐं तदनन्तरम् ईं तदनन्तरम् औं इति त्रिखण्डी बीजम् उच्चार्य त्रिपुरा मुद्रा एव त्रिखण्डा मुद्रा। मुद्रा त्रिखण्डैषा महामुद्रा त्रिपुरा आवाहन कर्मणि। यत् यस्य प्रसंगः आसीत् याभिर्विरजिताः भिस्तु सम्मुखा त्रिपुरा भवेत्। मुद्राणां यद्यपि नवमुद्राः सन्ति, त्रिखण्डामारभ्य दशमुद्रा भवन्ति, किन्तु सर्वेषाम् एव समाहारः अष्टानां मुद्राणां भवति। योनिमुद्राणां सर्वेषाम् आहत्य भवति त्रिखण्डामुद्रायाम्। अतएव प्रोक्तं सम्मुखा त्रिपुरा भवेत्। एवम् अनल्पप्रयोगशरीरं द्वितीयं पटलं व्याख्याय इदानीम् 28सूत्रसन्दर्भस्य अनल्पप्रयोग बृहत्प्रयोगशरीरं, तत्र मारण मोहन उच्चाटन विद्वेषण वशीकार इत्यादीनां नानाविधप्रयोगानाम् अदभ्र अनल्पप्रयोगशरीरं द्वितीयं पटलं व्याख्याय इदानीम् 28सूत्रसन्दर्भस्य देवतासान्निध्यकरमुद्राविन्यासप्रतिपादकस्य तृतीयस्य पटलस्य व्याख्या लिख्यते। श्रीदेव्योवाच इत्यादि। त्रिपुरा संबंधिन्यो मुद्रा
मुद्रानाम काश्चन शक्तयः उक्तं च मोचयन्ति ग्रहादिभ्यः पाशौघं द्रावयन्ति च मोचनं द्रावणं यस्मात् मुद्राताः शक्तयो मतः। अत्र अन्यत्र अभियुक्तोक्तिरपि द्रावणात् पाशजालस्य पाशस्य द्रावणात् मोचनस्य तत्परस्य च मोचनात् मुद्रापीठमिति प्रोक्तं कामरूपं नमामि। तत्र काम पूर्ण जकाराख्य जकार ओड्याण श्रीपीठ इत्येतेषु एतेषु पीठेषु त्रिः कृत्वा मुद्राणामपि समन्वयः कर्तुं शक्यते। ये कस्मिंश्चित् प्रसिद्धात् ग्रन्थात् उदाहरितं वर्तते। परिवर्त्य करो इदानीं त्रिपुरा त्रिखण्डा महामुद्रा कथं निर्मीयते इत्यस्य विवेकः वर्तते। एकस्तु गुरोः सकाशात् मुद्राणां निर्माणविधिः सम्यक्तया ज्ञातव्यम् और या मुद्रा निर्मीयते सा मुद्रा ग्रन्थेषु शास्त्रेषु तस्याः मुद्रायाः यादृशं निरूपणं वर्तते तदनुसारी एव स्यात्। तो एवं मुद्राणां सृष्टिर्भवति। त्रिपुरा सम्बन्धिन्यो मुद्रा तत्र मुद्रा नाम तत्र मुदं राति इति मुद्रा इति मोचयति ग्रहादिभ्यः द्रावयति पाशजालम् इति मुद्रा। एवं मुद्रापदस्य बहुविधा अर्थाः सन्ति। क्वचित् मुद्रा भवति साभिप्रायनिवेशनं, वाक्ये साभिप्रायनिवेशनं मुद्रा भवति। नाट्यशास्त्रे और काव्ये साहित्ये भी मुद्रा भवन्ति, किन्तु नाट्यशास्त्रे या मुद्रा भवति मुखमुद्रादिकं करपादादिभिः या मुद्राः प्रदर्श्यन्ते वाक्ये साभिप्रायनिवेशनार्थं मुद्राणां प्रदर्शनं भवति। अत्र तु भावनासौकर्याय भवति। भावनायां समर्पकत्वेन मुद्रादीनां तर्हि एव प्रोक्तम् आधारनवक मुद्रा शक्तयः मुद्रा वैभव भावनम्। अथ तृतीये पटले सर्वानुवाद दर्पणं लिख्यते। दिव्योवाच इत्यादि भवेदित्यन्तस्य स्पष्टो अर्थः। परिवर्त्य करौ स्पृष्टौ अंगुष्टौ कारयेत् समौ अनामान्तर्गते कृतौ तर्जन्यौ कुटिलाकृति कनिष्ठे नियुञ्जीत निजस्थाने महेश्वरी त्रिखण्डेशा महामुद्रा त्रिपुरा आवाहन कर्मणि त्रिपुराम्बिकायाः श्रीचक्रादौ यन्त्रविग्रहादौ आवाहनार्थं त्रिपुरा मुद्रया आवाहनं क्रियते। यद्यपि आवाहनी मुद्रा पृथक् भवति तत्तु अनामिका मूले अंगुष्ठाग्रं नियुज्य हस्तौ संयोज्य भवति आवाहयामि। एवं तामेव युज्यीकृत्वा भवति संस्थापयामि स्थापयामि। अवगुण्ठिता भव सस्यता भव अवगुण्ठिता भव सुप्रसन्ना सम्मुखी भव। किन्तु त्रिपुरायाः आवाहनकर्मणि अस्य मुद्रायाः भगवत्याः सुषुम्ना मार्गेण प्रवहन्नाडीरन्ध्रेण निर्गमय्य पुष्पादिषु देवीम् आवाह्य चैतसंविदात्मकां देवीम् आवाह्य चक्र विग्रहादौ आवाहनम्। अत्र त्रिपुरा आवाहनकर्म मुद्रा त्रिखण्डा मन्यते। यद्यपि तन्त्रालोकतन्त्रसारे तन्त्रालोकारेण सर्वा खेचरी मुद्रा एव प्रशस्ता इति प्रतिपादितं तत्र साधितं, किन्तु अत्र अर्जनादौ या मुद्रा वर्तते तस्याः मुद्रायाः एव प्रदर्शनं क्रियते। तो तत्र दशमी मुद्रा अर्थात् त्रिखण्डी मुद्रा सर्वाधिका मन्यते। परिवर्त्य परस्परं क्षिप्ताङ्गुलीकृत्य एवं परस्परं क्षिप्ताङ्गुलीं कृत्वा परस्परं क्षिप्ताङ्गुली अस्य अपरं वर्तते योनिमुद्रां निर्माय और कनिष्ठिकाम् अंगुष्ठाग्रं नियुज्य और मध्यमाग्रं नियुज्य एवं भवति त्रिखण्ड। तो एवं अयमर्थः प्रथमम् आत्मीयो हस्तौ परिवर्त्य अंगुष्ठौ परस्पर पृष्ठौ एवं सृष्टः कृत्वा समुच्चित मध्यमा अंगुष्ठौ परस्पर सृष्टौ कृत्वा समुच्चित मध्यमा अंगुली समुच्चितं स्यात्। उभय पार्श्वे व्यत्यासेन
अंतर्गत अस्य अनामिका उभयोः ये अनामिका उभयोः अंतर्गता भावयेत् व्यत्यासे व्यत्यासेन अस्य अनामिका अत्र भवति दक्षपादस्य अत्र भवति व्यत्यासेन अंतर्गतनामिके तर्जन्ये ये तर्जन्ये कुटिलाकारे विधाय पुनः कनिष्ठे समे निजस्थाने नियुञ्जात् कनिष्ठ के निज स्थाने नियुज्य और अंगुष्ठाग्रम नियुज्य ये भवति त्रिखंडी मुद्रा इति द्वितीयं नियुञ्जात् इति इयम् आवाहन मुद्रा त्रिखंडा तो तत्र आवाहन मुद्रा इति अनेन ऋजुमर्शनीकारेण केवलं यथा यथोक्तम् एव अनुदितं महामुद्रा त्रिपुरा आवाहन कर्मणि यत्र आवाहन इति स्थाने उपस्थानं स्यात् यतो हि महापद्मनान्तस्थे कारणानंद विग्रहे सर्वभूतहिते मातरि ये हि परमेश्वरी तत्र एवं विधः आवाहनं भवति अवशिष्टाभिः आवाहिता भव संस्थापिता भव सन्निहिता भव अवगुण्ठिता भव किं सुप्रसन्ना भव वरदा भव इत्यादि तत्र आवाहिनी मुद्रया भवति वस्तुतः आवाहनं किन्तु अत्र अर्थरत्नावलीकारमते त्रिपुरया त्रिपुरा मुद्रायाः आवाहनं क्रियते अत एव आवाहनी मुद्रा च परिवर्त्य करौ हस्तौ अन्योन्यं तथा स्पष्टाङ्गुली भवता तथा कृत्वा अंगुष्टौ कारयेत् समम् उभयकरज्येष्ठाङ्गुलिद्वयं समं कुर्यात् परस्परस्पृष्टौ दण्डाकारो भव तथा अनामान्तर्गते चित्वा अनामा मध्यमा तर्जन्योः अंतर्गतं कृत्वा अनामान्तर्गते कृत्वा उभयकराणाम् अंगुलिद्वयम् अधः कुर्यात् इति भावः कनिष्ठिके नियुञ्जीत निजस्थाने महेश्वरी कनिष्ठिका स्वस्थाने एव कनिष्ठिकाद्वयं नियुञ्जीत तो एवं भवति कनिष्कांगुली पूर्वं यथा स्थिते तथा कुर्यात् न तु अंतर्गते इति यावत् तो त्रिखंडेयं महामुद्रा त्रिपुरावाहन कर्मणि इयं रचिता मुद्रा त्रिखंडा संज्ञा त्रिपुरा आवाहन कर्मणि नियुञ्जीत मध्यमे कृत्वा अच्छा मध्यगे कृत्वा कनिष्ठांगुष्ठरूपिते तर्जन्यौ दंडवत् कृत्वा मध्यमो परिनायकी उपरिना अनामिके एषा तु प्रथमा मुद्रा सर्वसंक्षोभणकारिणी अंगुष्ठ मध्यगे मध्यगं कृत्वा अंगुष्ठा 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 कनिष्ठांगुष्ठरूपिते कनिष्ठिका अंगुष्ठरूपिते मध्यगे कृत्वा कनिष्ठांगुष्ठरूपिते अंगुष्ठरूपिते तर्जन्यौ दण्डवत् कृत्वा मध्यमोपरि एषा तु प्रथमा मुद्रा सर्वसंक्षोभणकारिणी एतस्य एव मुद्राया मध्यमे सरले यथा तो अस्मिन्नेव तर्जनी केवलं तर्जन्या यदानीं तर्जनी सरला भवति तर्हि सर्वसंक्षोभणी यदानीं तर्जनी और मध्यमा उभयोः सारल्यं भवति तदानीं भवति सर्वविद्रावली मध्यमे मध्यमाङ्गुली मध्यगे मध्यस्थानं गते यथास्थानस्थिते कृत्वा इदमनामिके इत्यस्य विशेषणं कनिष्ठिकाङ्गुष्ठ चतुष्टय आरोपिते इत्यर्थः दण्डवत् कृत्वा दण्डाकारेण अभिप्रसार्य मध्यमोपरि मध्यमाया उपरि प्रथमादर्शनीयासु मुद्रासु मध्ये त्रिखण्डा मुद्रा पूर्वोक्ता त्रिपुरावाहनकर्मणि नियुक्ता अयमर्थः प्रथमम् उत्तानौ हस्तौ विधाय उत्तानं कृत्वा तर्जन्यौ दण्डवत् तर्जन्यौ अंगुलिभ्यः विश्लिष्टं प्रसार्य इतराभ्यः अंगुलिभ्यः विश्लिष्टं कृत्वा प्रसार्य कनिष्ठांगुष्ठारोपिते अनामिके अनामिका कनिष्ठांगुष्ठारोपिते अनामिके
परस्पराश्लिष्टे परस्पर आश्लेष पूर्वकं श्लिष्टे यथास्थानं मध्यमोपरि कुर्यात् मध्यमया उपरि अंगुष्ठ अनामिका यथा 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 तथा विश्लिष्टं कुर्यात् एवं भवति सर्व संक्षोभे मध्यगे कृत्वा आरभ्य सर्वसंक्षोभणकारिणी इत्यन्त्यस्य व्याख्या लिख्यते मध्यमे मध्यगे कृत्वा मध्यमायाः मध्यमे उङ्गलिद्वयोर्मध्ये मध्यमां कृत्वा मध्यस्थितं करोति इति यावत् मध्यमोपरि अनामिके इति दक्षस्य अनामिकाया उपरि वामनामिका मध्ये वामस्य अनामिकाया उपरि दक्षनामिका मध्ये तर्जन्यौ दण्डवत् सरलं कुर्यात् सरले कुर्यात् एषा तु प्रथमा मुद्रा रचित एषा मुद्राणां प्रथमा सर्वसंक्षोभणकारिणी इति संज्ञा तो मध्यमा यदानीं केवलं तर्जनी भवति तदानीं सर्वसंक्षोभणी यदानीं मध्यमा और तर्जनी उभयोः सारल्यं भवति तदानीं भवति सर्वविद्रावणी और यदानीं मध्यमा तर्जनीभ्यां येषाम् अंकुशाकाररूपां क्रियते अंकुशाकाररूपः तदानीं भवति आकर्षणी मुद्रा एवं मध्यमा त्रिखंडी सर्वसंक्षोभणी सर्वविद्रावणी सर्वाकर्षणी इति एकसदृशं भवति पुटाकारो करौ कृत्वा संपुटं पुटाकारं करौ कृत्वा तर्जन्यौ अंकुशाकृति तर्जन्यौ अंकुशाकृतिः परिवर्त्य क्रमेणैव मध्यमे तदधोगते क्रमेण देवितेनैव अनिष्टानामिके च संयोज्य निबिडा सर्वा अंगुष्ठ अग्र देशतः मुद्रेयं परमेशानी सर्वावेशकरी ये सर्वावेशकरी और मतांतरे सर्ववशंकरी मुद्रा भवति अस्य अर्धरत्नावलीकार सार्धद्वयमावेश मुद्रा प्रतिपादनौ पुटाकारौ सृष्टौ एवं सृष्टौ अंकुशाकृति अंकुशाका तदोगते तर्जन्योर अधोगते संयोज्य निबिड़ा त्रिधा कार्या सर्वांगुलया अग्रदेशतः अग्रप्रदेशे अयमर्थः आदौ संपुटं तदनन्तरम् अन्योन्यं गृहीतं कृत्वा तदनन्तरं अंगुष्ठस्य अग्रभागः प्रसार्य अग्रभागः स्पृशन् मध्यमांगुली परस्परः परिवृत्य तेनैव क्रमेण कनिष्ठानामिकी दृढ़ा कृत्वा पुनर्ज्येष्ठांगुलिद्वयम् अंकुशाकृतिः तर्जन्याग्रे स्थापयेत् इति द्वितीयम् आवेशकरी चतुर्थी मुद्रा हस्तयोः पुटाकरणं पराङ्मुखेन इति सम्प्रदायः तत्र पराङ्मुखेन आदौ एवं कृत्वा तदनन्तरं घृतिताङ्गुलिः ग्रथनं पश्चात् भवति आदौ पराङ्मुखी क्रियते तदनन्तरं ग्रथनम् अच्छा पुटाकारो करौ इत्य सर्वावेशकरी इत्यन्तस्य अयमर्थः पुटाकारो करौ कृत्वा परामुखत्वेन करौ पुटाकारो कुर्यात् ततः तर्जन्यावङ्गुष्ठाव आकृति अंकुशाकारेण कुर्यात् तथा तर्जन्यधोगते मध्यमाङ्गुली परिवर्त्य क्रमेणैव कुर्यात् हे देवी तेनैव कनिष्ठानामाङ्गुलिचतुष्टयं कुर्यात् निबिडं दृढं यथा भवद्यथा कुर्यात् अंगुष्ठाग्रावदेश इति अंगुष्ठौ ज्येष्ठाङ्गुलिद्वयं मुद्रायाः अग्रदेशे स्थिरम् इयं मुद्रा सर्वावेशकरी अर्थात चतुर्थी मुद्रा भवति सम्मुखो तु करौ कृत्वा ये सम्मुखं कृत्वा अनामिके सरले तद् हस्त तर्जनीद्वयं तद्धस्ततर्जनीद्वयं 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 दण्डाकारौ ततोऽङ्गुष्ठौ मध्यमा नखतेशतौ मुद्रेशौ उन्मादिनी नाम्ना क्लेदिनी सर्वतेश ये सर्व अनुमादिनी मुद्रा भवति
अस्यास्त्वनामिका युग्मं मदः कृत्वाङ्कुशाकृतिः। अस्मिन्नेव मुद्रायां यदि अनामिकायाः अंकुशाकृतिः अनामिका अंकुशाकृतिः क्रियते अस्यैव नाम सर्वाकर्षणी मुद्रा भवति। वद्रे अर्धरत्नावलीकारेण अपि और शब्द अस्य अर्धरत्नावलीकारेण अपि ऋजुवर्षिणीकारेण अपि अस्यैव मूलस्यैव अनुवादः कृतं, किमपि वैशिष्ट्यं तत्र नास्ति। किन्तु सम्प्रदायभेदेन सर्वोन्मादिनी अस्याः पूर्व सर्वावेशकरी और सर्ववशङ्करी इति भेदः वर्तते। अस्यास्तु इति अर्धं पद्यं वहाङ्कुशमुद्रा प्रतिपादनम्। अस्या सर्वोन्मादिनी मुद्रां निर्माय यदि अस्याम् एव अङ्गुष्ठौ तर्जन्यौ तत्र किं क्रियते, अंकुशाकृतिः क्रियते, वक्रम् अस्य नाम भवति सर्वोन्मादिनी मुद्रा। अधः कृत्वा अन्तर्मुखीकृत्य अंकुशाकृति अंकुशाकाररूपे तेनैव तर्जन्यादौ अपि तेनैव क्रमेण विनियोजयेत। इयं महाकुशा मुद्रा सर्वा कार्यार्थ साधने। तत्र सर्वयोषितादि विद्रावणं फलम् अत्र केवलं तस्य प्रशस्त्यर्थं विद्याया स्तुत्यर्थं वर्तते। मुद्रायाः इयं महाङ्कुशा मुद्रा सर्वकार्यार्थ साधिनी। अनेन महाङ्कुशा मुद्रया सर्वाणि कार्याणि सिद्ध्यन्ति। सभ्यं दक्षिणदेशे तु वामं दक्षिणदेशे और दक्षिणं सभ्यदेशतः बाहुं कृत्वा महेशानि हस्तौ संपरिवर्त्य च कनिष्ठा नामिके देवी युक्त्वा तेन क्रमेण च तर्जन्या समाक्रान्ते सर्वोर्धम् अपि मध्यमे। एक मध्यमा मध्यमा सर्वोर्धम् अपि सर्वोपरि मध्यमा एवं सर्वोर्धम् अपि मध्यमे द्वे मध्यमे सर्वोपरम सर्वोपरि और अंगुष्ठौ तु महेशानि अंगुष्ठौ तु महेशानि कारयेत् सरलावपि। अंगुष्ठौ तु महेशानि कारयेत् सरलावपि। ये एवं अंगुष्ठान् सरलान् ये क्वचित् तु ईषत् चलितांगुष्ठा खेचरी भवति। इमा सा खेचरी नाम्ना मुद्रा सर्वोत्तमा प्रिये। कार्ये सरलावपि क्वचिदैकस्मिन् शास्त्रे मया एवम् अधीतम् ईषत् चलितांगुष्ठा खेचरी भवति। इयं सा खेचरी नाम्ना मुद्रा सर्वोत्तमा प्रिय। विरचितेयं महादेवी सर्वतेजोपहारिणी सर्वेषां यक्षरक्षांसि सर्वेषां तेजांसि आकर्षयति। बद्धयैवैतया देवी दृश्यते साधकोत्तमः योगिनी सर्ववृन्देषु ज्वलत्प्राकार सम्यक्। योगिनी वृन्दाः एनाम् अस्य खेचरी मुद्रायाः ज्ञातुः ज्ञातारं ज्वलत्प्राकार सन्निभः अवलोकयन्ति। महत्तेजस्वी जायते। डाकिनी राकिनी लाकिनी वृन्दैर्लाकिनी काकिनी गणे। डाकिनी राकिनी तत्र डरलकसाः स्वादिष्टान अनाहत मणिपुर स्वादिष्टान मूलस्थान आज्ञा। अत्र स्थितानां डाकिन्यादि योगिनीभ्यः ध्यातेयं परमेश्वरी। यह खेचरी मुद्रां सम्यक् जानाति स एभ्यः योगिनीनां भवेत् प्रिया। तत्र परात्रिशिकायां लिखितं योगिनीनां भवेत् प्रियः। स योगिनीभ्यः स तु ध्यायते। एतया ज्ञातया देवी योगिनीनां भवेत् प्रिया। अज्ञातया योगिनीनां भवेत् पशु। योगिन्यः तं पशुवत् प्रताडयन्ति। पशवः ये गर्दभः गोखराजादयः ये गोपालिकाभिः प्रताड्यन्ते यष्टिकया और वाक्पारुष्येण प्रताड्यन्ते। तद्वत्ते भवन्ति योगिनीनां पशवः। यः मुद्रां जानाति खेचरीं जानाति ते सर्वे स योगिनीनां भवेत् प्रियः। अच्छा जी। यतः समयमुद्रेयं सर्वासां परिकीर्तिता प्रयततो अप्रयतो वापि शुचौ देशे यथवा शुचौ उच्छिष्टो वा शुचिर्भूत्वा भुञ्जानो मैथुने रतः मुद्राया मध्यमाङ्गुल्यौ परिवर्त्य क्रमेण तु
क्रमेण तु पार्थिवे स्थानके यक्त्वा सत्यः खेचरतां व्रजे। ये पृथ्वी पार्थिवे स्थाने पार्थिवं स्थानं भवति, पृथिव्याः स्थानम् अत्र लिखितं यतः सम उच्छिष्टो वा शुचिर्भूतस्य खेचरी मुद्राया, यतो हि आकाशः सर्वव्यापकः आकाशो वकाशः, तो आकाशे शुचि अशुचि इति विवेकः इति भेदः न भवति। यतः समयमुद्रेयं सर्वासां परिकीर्तिता, तो प्रयतो अप्रयतो वापि यत्नपूर्वकं वा यत्नं अशुद्धः अनवहितः सन् अशुचः मेध्ये शुचौ अमेध्ये अस्या एव मुद्रायाः सम्बन्धनं खेचर्याः शक्तिचक्रं तु क्षमस्व विसर्जयति उपरि अस्माभिः पठितं पूर्वं। तो अस्य मुद्रायाः यत्र क्वापि अस्य निबन्धनेन, किन्तु अत्र निबन्धनेन करपादादिनिबन्धनं नै, किन्तु अस्य पुरा यत् खेचरी मुद्रायाः पारमार्थिकं रूपं यत् प्रोक्तं, चिबुकं योजयित्वा तु षोडशस्वरमण्डले उड्याणबन्धं निर्माय चिबुकं तत्र कूपरे नियुज्य एवं उड्याणबन्धे चन्द्र सूर्य अग्निरोधेन यद्वा अग्निसूर्यचन्द्ररोधेन मूलशक्तेः निकुञ्जनेन अर्थात् ऊर्ध्वगामिनीं कुण्डलिनीं कृत्वा रसनामन्तरां कृत्वा, रसना भवति जिह्वाग्रं, तं परिवर्त्य अनचके धारयेत् करम्। अचक भवति अकारम् आरभ्य तत्र यूनरिलिग् ए औ ऐ औच् एभ्यः निर्दिष्टानां स्वराणां चिन्तनं न कुर्यात्, अर्थात् वृत्तिविसर्जनं कुर्यात्। एषा सा खेचरी मुद्रा पुनमनात्वं प्रयच्छति। अनया एवं ये द्वितीया खेचरी मुद्रा भवति अनुष्ठेय, तत्र हस्तेन न निर्मेय, हस्तेन तद्दिनं साजखेचरी मुद्रा भवति। तद् ह्यः अस्माभिः ये अस्य खेचरी मुद्राया हकार सकार हकार फकार रकार एकार सारुस्वारः अस्य पंचव्योमाम्बा पंचव्योमाम्बा अस्मिन् खेचरी मुद्रायाम् अनुस्यूता वर्तते। तो अनया रीत्या खेचरी साध्यते और अस्याः मुद्राया रचिता बद्धा चेतित्र कररचनं रचना और बद्धा तत्र वृत्तिः चिमण तालुमूले जिह्वाग्रं समारोप्य और अग्नि सूर्य चंद्र सूर्याग्नि निरोधेन और शक्तेः आकुंजनेन रसनाम् अंतरां कृत्वा अनचके मनः धारयेत्, अर्थात् न किंचित् अपि चिन्तयेत्। गीतासु यत् प्रोक्तं रामचंद्र महाभागा शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किंचिदपि चिन्तयेत्। तो न किंचिदपि चिन्तयेत् अर्थात् समस्त वृत्ति विसर्जनस्य उपायः खलु मुद्रा खेचरी मुद्रा। सत्यमाचार्य सत्यं। यतो केवलं जनैः पठ्यते एव। बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किंचिदपि चिन्तयेत्। तत्र चिन्तनं कथं न कुर्यात्, चिन्तनं वृत्तिविसर्जनं कथं कुर्यात् इति केनापि न ज्ञायते। तो तत्र अस्य खेचरी मुद्रया वृत्तिविसर्जनं भवति। यतः समयमुद्रेयं सर्वासां परिकीर्तिता प्रयतो अप्रयतो वापि तो मुद्रा विरचनम द्वितीयं मुद्रा निबंधनम। मुद्रा निबंधनम तत्र पुरा प्रोक्तं चंद्र सूर्याग्नि संकोचेन और शक्ति कुंडलिन्याः शक्त्याः आकुंजनेन और तालुमूले रसनाग्रं दत्वा और वृत्ति विसर्जनं कृत्वा न किंचित् अपि चिन्तयेत्, एवं सिद्ध्यति खेचरी मुद्रा। तद्भवति खेचरी मुद्रायाः बन्धनम् और हस्तेन भवति खेचरी मुद्रायाः रचना। खेचरी मुद्राम् उरी कुर्यात् इति उमानन्दनाथः इति नित्योत्सवतन्त्रे उमानन्दः खेचरी मुद्राम् उरी किया। खेचरी मुद्रायाः निबन्धनम् और खेचरी मुद्रायाः दर्शनं स्थिति पृथक् पृथक् वर्तते। यद्यपि उभयोः योगपद्यम् अपेक्षते,
तथापि महात्म्यदिशा कर्पादादिप्रक्षेपेण या मुद्रा निर्मीयते तस्य बहुकारः महेश्वराभिनवगुप्तेन अपि न कृतं। मुद्रा नाम मनसः एव व्यापारः। समस्तयोगिनी चक्रसन्निधिकरणपटीयसी मुद्रा इति भावः। योगिनीनां ब्राह्म्यादि उल्लसितानां सर्वासां शक्तीनां तत्र योगिनीनाम् इति पदेन अर्थरत्नावलीकारेण केवलम् अस्य अर्थरत्नऋजुविमर्शिनीकारेण योगिनी इति पदेन डरलकसः इत्यादि कूटेभ्यः निर्दिष्टाः योगिन्यः अभिप्रियन्ते इति प्रतिपाद्यन्ते। और अत्र शब्द अनेन द्वितीयेन अर्थरत्नावलीकारे ऋजुविमर्शिनीकारमते डरलकस इत्यादीनामेव तत्र योगिनीपदेन निर्देशः भवति और अर्थरत्नावलीकारेण ब्राह्म्यादीनामपि योगिनीत्वं स्वीकृतं। काश्मीरकानां मते एवं योगिन्यः भवन्ति। बिन्दुकण्ठसमायोगात् प्रविकास्य शिरोम्बुजम्। अत्र ज्ञानसारे सूर्यचन्द्रामेरोधेन मूलशक्तिं निकुञ्च्यत कुञ्चिकयोधघाट्य द्विरष्टकमलोदरे द्विरष्टः षोडशदले रौद्री कुञ्चिका भवति। तत्र रुद्रसूच्याग्रेण तत्र भवति अस्य उत्कीलनादि मन्त्रेषु अपि प्राप्यते। और दशमद्वारे रौद्री कुञ्जिका भवति चाबीजदेशभागायां तया द्विरष्टकमलोदरे किं भवति तत्र ताला इति नामधेया भवति, अर्गला भवति। तम् उद्घाट्य रसनामन्तरा कृत्वा रसना जिह्वाग्रं परिवृत्य नासाग्रे रोपयेत् दृशौ। नासाग्रे दृष्टिम् आरोपयेत्। यवमात्र त्रिकोणं तु मीलनोन्मीलनात्मकम्। एक यवमात्रं त्रिकोणं तु मीलनोन्मीलनात्मकम्। एक यवमात्रं त्रिकोणं यत् त्रिकोणं यदि द्विभुजं भवति तर्हि तस्य मीलनोन्मुखम्, और यदि ऋजु ऊर्ध्वमुखं भवति तदानीम् उन्मीलनात्मकम्। लिहन् स्वरसनाग्रेण रसनाग्रं परिवर्त्य तालुमूले निक्षिप्य तत्र उन्मीलनात्मकं त्रिकोणं भावयन् तस्य रसनाग्रेण रसम् अमरवारुणीं पिबेत। अमरवारुणी भवति इन्द्रवारुणीं पिबेत। तथा यस्रावः भवति तस्य नाम अमरवारुणी अर्थात् अमृतम्। तदा समरसी सदा समरसी भूतं मनः शून्ये निवेशेत्। एषा सा केचिरी मुद्रा हनुमनात्वप्रदायिनी। तो अनया इति यावत्तु भवति मुद्रायाः निबद्धनम्। और अंगुल्यादीनां परिवर्तनेन भवति खेचर्याः रचनं, मुद्रा विरचनं, मुद्रा रचना। मुद्राया मध्यमाङ्गुल्यौ परिवर्त्य क्रमेण तु अस्याः खेचरी मुद्रायां मध्यमे अङ्गुल्यौ परिवर्तिते। तथा कृत्वा इत्यर्थः पार्थिवे स्थाने युक्त्वा ताम् एवं विधां इतरः परिवर्त्य वत् तम् एवं विधां वत् इतरतः परिवर्त्य तर्जन्यङ्गुष्ठचतुष्टयं पूर्ववत् स्थापयेत्। तर्जन्य अंगुष्ठचतुर्पूर्ववत् स्थापयित्वा पूजितमहाचक्रपार्थिवभागपश्चिमद्वारे यत्र एवं चक्रं निर्माय खेचरी यथा अहं दर्शयामि, खेचरी मुद्रां प्रदर्श्य और पार्थिव स्थाने यत्र यत् चक्रस्य पूजनं क्रियते तत्र स्थापयेत्। तर्जन्यङ्गुष्ठ तत्र भवति महाचक्रपार्थिवभागम् अर्थात् भूपुरं। भूपुरस्य पश्चिमद्वारप्रदेशे पूर्वाभिमुखा पूजां कुर्वतां पश्चिमद्वारमुखः भविष्यति अर्चकस्य पुरतः। तत्र नमस्कृत्य पञ्चाङ्गनमस्कारपूर्वकाम् इमां संहारमुद्रां संयोज्य अत्र अस्य मते द्वितीयाषोडशीकारणौ मते संहारमुद्रा एव खेचरी।
समाराधितं शक्तिचक्रं चिदरसतया विलीनं परिभाव्य हे बोधगगने चरति इति चिन्तयेत् स्वस्यापि तत्सिद्धया इति तदनन्तरम् अस्य बोधचक्रे बोधगगनं भवति चिद्गगनं चिदाकाशे चिदाकाशे वृत्तयः व्याप्नुवन्ति वृत्तीनाम् आकाशे व्याप्तिरेव तावत् भवति इति चिन्तयन् स्वस्यापि तत्सिद्धये अत्र इदं महद्रहस्यम् अस्ति खेचरी मुद्राया अतीव रहस्यं साम्प्रदायिकं रहस्यं किं त्रिविधा खेचरी मुद्रा अंगुलिविरचनात्मा काचिदुक्ता अंगुलिविरचनात्मा ये अत्र कफोणी इत्यस्य कुरुपरे वाम कुरुपरं कफोणी इति स्थाने संस्थाप्य पादादि अंगुल्यादि संयोजन निबन्धनेन भवति एकः प्रकारः द्वितीयः बोधगगनचारिता काचित् फलात्मा न व्याख्यानारः तस्य पंचयोगिनी तत्र भवन्ति पंचयोगिन्यः व्योमगा व्योमचारिणी व्योमेशी व्योमस्था और व्योमगा व्योमस्था व्योमेशी व्योमचारिणी व्योमगा और किं भवति व्योमगा पंचव्योमाम्बा रूपिण्यः भवन्ति पंच आकाशस्य अधिष्ठात्र्यः तन्न व्याख्यानारः तत्र खेचरी बीजं गुरोः मुखात् हकार सकार खकार फकार रकार ऐंकार इति गुरोः मुखात् अधिगम्य तस्य नियोजनेन एव सर्वं बोधगगने चिद्गगने अग्नितवों तस्य चारणं भवति व्याप्तिर्भवति अन्या द्वितीया एवं विधा खेचरी मुद्रा तृतीया काचिद् योगात्मा संस्थान विशेषानुसरण रूपा सद्यस्तत् प्राप्ति साधन तो योगात्मा खेचरी तत्र पदमासनम् उपविश्य और जिह्वा मूले एकः तन्तुः भवति स्नुहि अर्क वृक्षेण तत् प्रतिदिनं किञ्चित् तस्य छेदनं क्रियते पुनः तस्मिन् त्रिफलाचूर्णेन तस्य घर्षणं क्रियते और जिह्वाया चालनं दोहनं क्रियते एवं कृते सति ये जिह्वा अतीव लम्बायमाना भवति तां परिवर्त्य और कटोरे अर्थात कोटरे तालुमूले निविश्य यत्र इन्द्रघराटी भवति तत्र जिह्वां संस्थाप्य और वृत्तिशून्यं मनः कृत्वा तस्य खेचरी सिद्धिः भवति स खेचरी आकाशे तस्य यत्र क्वापि गमनं सम्भवति खेचरी मुद्रा भोवीजी कति प्रकारा भवति त्रिप्रकारा एकास्तु मुद्रा विरचनं रच्यते मुद्रायाः द्वितीयः भवति मुद्रा चिद्गगने हे गगने चिदाकाशे चरति इति खेचरी द्वितीया मुद्रा तृतीया मुद्रा भवति ये योग मुद्रा योगेन खेचरी सिद्धि खेचरी क्रिया भवति तत्र खेचरी मुद्रा जिह्वां परिवर्त्य कूर्परे तालुमूले नियुज्य वृत्तिविसर्जनं कृत्वा कतिचित् अस्य अभ्यासपाठवेन योगी उड्डीनः याति तस्य नाम भवति खेचरी चिवुकं योजयित्वा तु षोडशस्वरमण्डले चन्द्रसूर्यनिरोधेन मूलशक्तिनिकुञ्चनात् रसनामन्तरा कृत्वा अनचिके धारयेत् अनचकम् अकार कमपि वर्णं स्वरं व्यञ्जनं वा न धारयेत् एषा सा ध्याता खेचरी ध्याता उन्मनात्वं प्रयच्छति ये खेचरी मुद्रा योगशास्त्रोक्त खेचरी मुद्रा भवति तया उन्मनी अवस्था प्राप्यते और वृत्ति विसर्जनं चिदाकाशे यत् बीजाक्षरादि बीजकूट गौहरादि प्रयोगेन या खेचरी भवति तेन चिदात्मना व्याप्तिर्भवति और ये हस्तेन यद् लीयते तेन देवी प्रीणाति चिबुकसंकण्ठ समायोगात् प्रविकास्य शिरोम्बुजं चन्द्रसूर्यनिरोधेन मूलशक्तिं निकुञ्जत अच्छा ये रौद्रीं कुञ्जिकोद्घाट्य इति अन्यत्रापि इति तत्र ज्ञानसारे यत्र हितं तत् अस्माभिः पूर्वम् अधीतमेव बद्ध्वा पद्मासनं योगी नाभाव अक्षेश्वरं यसे अक्षेश्वरः कः मनः इंद्रियाणां मनश्चास्मि इंद्रियाणाम् अधीश्वरः मनः
तं पद्मासनः मनः आकाशे न्यसेत्। अंतःशून्यं बहिःशून्यं शून्य कुंभ इवांबरे तद्वन्मनः मनसि शून्यतां भावयन् दंडाकारं तु तत्तावन् नयेत् यावत् कखत्रयम् यावत् कखत्रयं ख आकाशः क इति ब्रह्म ब्रह्मरंध्र कखत्रयं खे शिरसि खत्रयं शक्तिव्यापिनी समना रूपम आकाशत्रयं भ्रुविंदो प्रवृत्ति ब्रह्मरंध्रम संस्कृत तावत्तं दंडाकारं तु तत्तावत् तत् तन्मनं मनः यद्वा शक्तिं काखात्रयं केजरी भवति अत्र मुद्रा सर्वव्यापिनी समनी उन्मनी तत्र प्रथमा मुद्रा किं भवति खेज शक्तिः शक्ति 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 मात्रावच्छिन्न आकाशः व्यापिनी व्यापिनी मात्रावच्छिन्नः आकाशः समनावच्छिन्न आकाशः एवं भवति परमाकाशत्रयम् निगृह्य ततः तत्पूर्णं प्रेरयेत् खात्रयेण तु एतां बद्ध्वा महायोगी खे गतिं प्रपद्यते स योगी सर्वव्यापकः सन् आकाशादौ अपि तस्य निरगला गतिर्विद्यते। स्पष्टम्? परिवर्त्य करौ स्पृष्टौ वर्धचन्द्राकृति प्रिये तर्जन्याङ्गुष्ठयुगलं युगपत्कारयेत् ततः अधः कनिष्ठिकावष्टब्धे मध्यमे विनियोजयेत् तथैव कुटिले योज्ये सर्वाधस्तादनामिके बीजमुद्रे यमचिरात् सर्वसिद्धिप्रदायिनी। ये सप्तमी मुद्रा आसीत् खेचरी मुद्रा अष्टमी मुद्रा बीज मुद्रा भवति तत्र करौ परिवृत्य अर्धचन्द्राकृतिः भवति स्पृष्टौ तर्जनी अंगुष्ठयुगलम् अर्धचन्द्राकृतिः कुशा अर्धचन्द्राकृतिः जाता तदनन्तरं कनिष्ठौ अष्टाब्ध मध्ये मध्यमायाः अभ्यन्तरे कनिष्ठिकाम् एवम् अवष्टभ्य अधकनिष्ठिका अवष्टभ्ये मध्यमे विनियोजये तथैव कुटिले योज्ये एवं अर्धचन्द्राकृतिः एवमपि भवति एवमपि बीजमित्र सर्वबीजमुद्रा क्वचित् एवमपि सर्वबीजमुद्रा एवमपि अर्धचन्द्राकृतिः एवं अर्धचन्द्राकृतिः न भवति सर्वदस्तादन बीजमुद्रे यमचिरा सर्वसिद्धि प्रवति अनया बीजमुद्रया सर्वविधाः सिद्धयः प्राप्यन्ते। अंतरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः तालूले एकः इन्द्रघराटी इति नामधेयः भवति तत्र जिह्वायाः छेदनेन दोहनेन विपरीतचालनेन यदि जिह्वा तावत्पर्यन्तं प्राप्नोति ततः जिह्वाग्रेण ततः इन्द्रवारुणी तत्र तस्य स्रावः भवति तेन योगी अजरः अमृतः अजरताम् अमृतत्वं प्राप्नोति तस्य जरा इत्यादिकं न बाधते और मृत्युभीतिः योगिनः अपगच्छति। तर्जन्यंगुष्ठयुगलम अर्थात अंगुष्ठयुगलम तर्जनी कनिष्ठिकावब्धे कनिष्ठिकाभ्याम अवष्टब्धे मध्यमे मध्यमांगुली कुटिले व्यत्यस्ते सर्वाधस्तां तर्जन्यंगुष्ठयुगल कनिष्ठिका मध्यमानां सर्वसिद्धि प्रवर्तिनी सर्वासाम अणिमादिमारभ्य और सर्व काम सिद्धि प्रदान सर्वसिद्धि प्रवर्तिनी भवति का बीज मुद्रा परिवर्त्यति अत्र अर्थरत्नावलीकार मते अन्योन्याङ्गुली विवर परिक्षिप्त अंगुली करौ कृत्वा परिवर्त्य एवं विवरेषु एवं दत्वा और तर्जन्यौ कुटिलाकृति तर्जन्य बीज अर्धचंद्राकृति अर्धचंद्राकारवत् कुर्यात् तत्र तनिष्ठिकावभ्ये मध्यमे विनियोजयेत् अर्धचंद्राकृति रूपतया स्थित तर्जनी अंगुष्ठयुगले तर्जन्य अंगुष्ठयुगले अत्र तर्जनी और अंगुष्ठयुगलस्य अर्धचंद्राकृतिः
क्वचित् एवं भवति, क्वचित् सम्पूर्णं प्रसार्यते। एवम् अर्धचन्द्राकृतिः रूपतया स्थित तर्जन्यङ्ग अधोदेशावस्थित मध्यमाङ्गुली अङ्गुलीद्वयावष्टब्धे कुर्यात् मध्यमाङ्गुल्योर्मध्ये कनिष्ठकाङ्गुलित्रयं धारयेत् तथैव कुटिले योज्ये सर्वाधस्तादनामिके। एवं मध्यमे कुटिलाकार अच्छा तत्र प्रथमात्मीयो आत्मीयो करो परिवर्ते इति जातं व्यत्यस्य विनियोजयेत् इति इयम् अष्टमी बीजमुद्रा। तथैव परिवर्तनक्रमेणैव अनामिके सर्वाधस्तात् ईषद् कुटिले युज्ये इत्यर्थः। बीजमुद्रेयम् अचिरात् सर्वसिद्धि प्रवर्तिकी सर्वास प्रवर्तिकी सर्व अणिमादि नवसिद्धीनां प्राप्तिः अस्य मुद्राया अस्याः मुद्रायाः निबन्धनेन भवति। इयं मुद्रता नाम्ना बीजमुद्रा सर्वसिद्धि प्रवर्तिकी अष्टमी मुद्रा इति। तत्र मध्यमे कुटिले कृत्वा इति जातं मध्यमे कुटिलाकार तर्जन्युपरि संस्थिते मध्यमा अनामिका गति तथैव ही कनिष्ठिके सर्वा एकत्र संयोग्य अंगुष्ठपरिपीता एधात् प्रथमा मुद्रा योनिमुद्रे इति संस्कृता। मध्यमे कुटिलाकार मध्यमा कुटिलाकारः तर्जन्युपरि संस्थिता। ये तर्जनी एका तर्जनी द्वितीया तर्जनी मध्यमा कुटिलाकारः तर्जन्युपरि संस्थिता मध्यमे कुटिलाकारे तर्जन्युपरि संस्थिता। तर्जनी उपरि संस्थिता ययोः ता एवमस्य तर्जन्युपरि संस्थिते अनामिका मध्यगते अनामिका अस्य अभ्यन्तरे जाता और तथैव हि कनिष्ठिकापि अभ्यन्तरे आगता। अभ्यन्तरे एषा तु प्रथमा मुद्रा योनिमुद्रा इति। योनिमुद्रा पृष्ठतः एवं भवति अग्रतः एवं भवति योनिमुद्रा इति कीर्तिता। एषा तु प्रथमा मुद्रा सर्वादिमुद्रा योनिमुद्रा भवति। प्रथमा आत्मीयौ करो परिवर्त्य प्रथमं यस्य निर्माणप्रकारं भवति मध्यमे इत्यादि पत्यतुं योनिमुद्रा प्रतिपादनपरं मध्यमे मध्यमाङ्गुली कुटिलाकार तर्जन्युपरि संस्थे तत्र बीज अत्र एवं मुद्रा निबद्धनं गुरोः मुखात् अवाप्य विज्ञाय तदनन्तरं शास्त्रे यत् लिखितं यदि तेन सम्यक् समन्वयः भवति तर्हि एव मुद्रा सम्यक् निर्मीयते इति अनुमीयते। मध्यमे इत्यादि पद्यद्वयं योनिमुद्रा प्रतिपादनपरं मध्यमे मध्यमाङ्गुली कुटिलाकार तर्जन्युपरि संस्थिते कुटिलाकार कारयोः तर्जन्योपरि संस्थिते। एता मुद्रा महेशानी त्रिपुरायां योदिता पूजा काले प्रयोक्तव्या यथानुक्रमयोगतः। व्यत्यस्तयोर अनामिकयोर्मध्यगते कनिष्ठिके कनिष्ठाङ्गुलीः सर्वा अङ्गुलयः एकत्र एकस्यां व्यक्तौ अंगुष्ठपरिपीडिताः। अंगुष्ठेन सर्वासाम् अङ्गुल्यः परिपीयन् अंगुष्ठाभ्याम् अयमर्थः आदौ वक्राकार तर्जनीद्वयोपरि संस्थितं मध्यमाङ्गुलिद्वयं विरजय्य पुनः परस्परं व्यत्यस्त तर्जनी मध्यमान्तरविवरगतानाम् आद्वयोपरिगतं च कृत्वा अनन्तरं च स्थितं मध्यमा अङ्गुलिद्वयमध्यगतं कनिष्ठाद्वयं विधाय पश्चादङ्गुष्ठद्वयं कनिष्ठिकाङ्गुलिद्वयाग्रप्रदेशे विदध्यात् इति इयं योनिमुद्रा नवमी। एषा तु इति तु विशेषे तुर्विशेष एषा तु एषा मुद्रा महेशानी त्रिपुरायां योदिता पूजा काले एषा तु प्रथमा मुद्रा। तु इत्यनेन विशिष्टं प्रथमा मुद्रा और अंतिमा मुद्रा भी एषा तु प्रथमा मुद्रा तु इत्यनेन किं भवति तुः विशेषे तस्याः मुद्रायाः अतीव वैशिष्ट्यं वर्तते। नवमी अपि इयं मुद्रा प्रथमा योनि उद्भूतत्वात् सर्वासां मुद्राणां योनीनां यतो वायुमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ते विसंविशन्ति तत्र चेष्टितं प्रमाणेन ये मुद्रा नाम चेष्टितं प्रमाणं भवति।
ये चेष्टितं प्रमाणं न्यायशास्त्रे तु न स्वीक्रियते, नाट्ये स्वीक्रियते, साहित्ये नाट्ये वा एवमाचार्य चेष्टितं प्रमा बराबर जे यदि शिरः कम्पनेन स्वीकारः अस्वीकार इत्यादिवत् तत्र वैदिकामन्त्राः यतो वा इमानि भूतानि जायन्ते येन जातानि जीव यत्प्रयन्तपि संविशन्ति इति योनिः एष योनिः सर्वस्य प्रभवाप्ययौ हि भूतानां माण्डूकश्रुति पठिताः या योनिः सा एव योनिः नाट्ये तत्र प्रमाणम् अनुसृत्य एवं विधा निरूप्यते। एषा एका चैव महामुद्रा योनिमुद्रा त्वमागता तया विभक्त आत्मा तु संक्षोभादि प्रभेदतः इति संकेतपद्धत्यां लिखितं वस्तुतः एका एव मुद्रा सा एव प्रथमा मुद्रा सा एव विभक्तात्मा सा एव मुद्रा सर्वश्रवणी सविद्राणी सर्वाकर्षणी सर्वशंकरी सर्वोन्मादनी सर्वमहांकुशा सर्वखेचिरी पर्यंत रूपेण सा एका एव मुद्रा नाना रूपान् गृह्णाति नाना रूपान् रूपं नानाविधं नानात्वं प्राप्नोति अतएव मुख्यत्वम् अस्य तु इति वैशिष्ट्यार्थं तुर्विशेषे इति कथयति अर्थरत्नावलीकारः। न किं नामधेयः ऋजुविमर्शनिकारः। तथा हि बाह्यपूजायां सर्वसंक्षोभणीमुद्राया प्राथम्यम् अभिमतं परमेश्वरेण। तो यद्यपि बाह्यपूजायां सर्वादौ सर्वसंक्षोभणी भवति तो अन्तर्यजनवेलायां महायोनिमुद्रायाः प्राथम न विरोधः इति। अच्छा अनेन मुद्रेण मन्त्रगता दोषाः अपि गुरुः योनिमुद्रादि निबन्धनेन नादश्रवणादिभिः मन्त्रगतान् दोषान् शोधयति इति लिखितम्। तो अस्य मुद्रायाः श्रीचक्रार्चनस्य प्रथमावरणसम्बन्धी या सर्वसंक्षोभणी मुद्रा भवति ताम् अपेक्षा अपि अस्याः महात्म्यम् अतिशेरते यतो हि अस्यां सर्वे इतराः सर्वापि अष्टाः मुद्राः अस्मिन् निगृहीताः वर्तन्ते तत्तद्बीजानि लिख्यन्ते। इदानीं मुद्राणां रचनाप्रकारः मुद्राणां स्थानानि महात्म्यम् उक्त्वा इदानीम् अस्य बीजमन्त्राणि येषां प्रदर्शनं बीजमुद्राणाम् उच्चारणसहैव भवति। द्राविणीं द्राम् इति सर्वसंक्षोभिण्याम् एताः सर्वसंक्षोभिण्याद्या त्रिपुरायाः भगवत्याः मातुः सम्बन्धिन्याः मया चिद्रूपेण आत्मना उदिता विमर्शपदवीं प्रापिताः यथानुक्रमयोगत उत्तिष्ठक्रमयोगत इति शिवम्। एवं ऋजुविमर्शिन्यां नित्याषूढे कारणवे शिवानन्दपरामृष्टस्तृतीयः पटलो गतः। तो अस्य मुद्रायाः बीजाक्षराणि भवन्ति द्राम् इति सर्वसंक्षोभिण्याः द्रीम् इति सर्वद्राविण्याः क्लीम् इति सर्वाकर्षिण्याः ब्लूम् इति सर्वावेशकारिण्याः सख इति सर्वोन्मादिन्याः क्रौम् इति सर्वमहाङ्कुशायाः हसख क्रौम् इति खेचर्याः अत्र पाठ अस्माकं क्रमे फ्रैञ् वर्तते इति खेचर्याः हसौम् इति बीजमुद्रायाः ऐम् इति योनिमुद्रायाः और हसैम् असग्रगीं हसौ इति त्रिखण्डी मुद्रायाः एवं अन्तर्यजनवेलायां द्राविति क्रमात् बीजक्रमः अन्तर्यागे बीजक्रमः तो बीजक्रमः बहिर्यागे भी तत्र महानैवेद्यादि अर्पणे पूजनादौ तत्र सर्वत्र दिव्याः अर्चनादौ मुद्राणां निर्माणम् और मुद्रा क्व प्रदर्शते। काचन मुद्रा दिव्याः नाभौ क्वचित् काचन मुखे काचन नेत्रयोः काचन जीवायां काचन कंठे। तो एवं अस्यापि रहस्यं गुरोः मुखादेव ज्ञातव्यं। यद्यपि शास्त्रे लिखितं नित्योत्सवादौ अस्य बहु विस्तरः विद्यते तथापि गुरुक्रमं सिद्धिदा गुरुवागेव सर्वे ग्रंथा की बहुत सी वट्टा जी सर्वे ग्रंथा विडंबका सिद्धिदा गुरु ओ ये बॉबी भट्ट जी जी कांग्रेस सर्वापि चतुर्विंशति मुद्रा ज्ञायन्ते गायत्र्या
जी, जी। संपूर्णम। जी, तुमुखं सम्पृक्तं तेव यत्कं विस्फुरन्तं द्विमुखं त्रिमुखं तेव चतुष्पञ्चममुद्राकर्मकारमुखं तेव व्यापकाञ्जलितं तथा प्रकटं यं पासञ्चादरकं तोन्मुखं मोहं प्रलम्बं मत्तुकं तेव मत्तं कोमविराग एतन्मदचरुविंशद्यपादोपरि कूर्मवराहकं सिंहाक्रांतं मुष्टिकं पल्लवं तथा सिंहाक्रांतं महाक्रांतं। सिंहाक्रांतं महाक्रांतं नहीं है। मद्गरं पल्लवं तथा। मुदगरं पल्पादं मुदगर पल्लवं भवति सिंहाक्रांतं महाक्रांतः। ये प्रथमा सिंहाक्रान्तं महाक्रान्तं तदा मुद्गरम्। मुदगरं पल्लवं तथा एतां मुद्रा न जानाति गायत्री निष्फला भवेत्। अत्र गायत्र्याः उपासना पद्धति प्रपञ्च सारे वयमध्येष्यामः श्वः परश्वः वा। इदानीं तु चिन्तामणिमन्त्रस्य सज बहुताद्यो वक्षते साधु चिंता मणिरभिमत काम प्राप्ति कल्पद्रुमोऽयम्। चिंतामणिः भवति मणि सदृशं भवति यस्य यं हस्ते निधाय यत्किमपि मनसि संकल्पः भवति तद् नूनं पूर्यते तस्य नाम चिंतामणि। तो अथ सज बहुतादौ जप ओम इत्यादि पठ्यताम् अथ सज बहुताद्यौ वक्तते साधुचिन्ता मणिरविमत काम प्राप्तिकल्पद्रुमोऽयम् अनलतकमरे सत्यान्तवामः प्रतिहिमरुचिखण्डेर्मण्डितो मन्त्रराजः रेखिरतिकात्मता उपस्कन्दो अनुस्तुप्त देवतो मेषा यान्तैः षड्भिर्वर्णैरङ्गं वा देवतार्धनारीपः ऐतसदर गङ्गा बद्धतुङ्गात्मोदीर्त्रिदशगणनताङ्ग स्त्रीक्षणा स्त्रीविलास भुजगपरकुतोलान् खड्गवह्नि कपालं परमभिधनुरीहो दिव्य दिव्यदजातिरम्बा। अस्य काश्यप ऋषिः अनुष्टुप्छन्दः उमेशा देवता और षड्भिड वर्णे राम रेणु नैरौंधा इत्यादि भी अस्य ध्यानं क्रियते और अस्य देवता अर्धनारीशः होते। भाव भाव ललितार्धनारिकं भीषणार्धमतवा महेश्वरं पाशसोत्पल कपाल शूलिनं चिन्तयेत् जपविधौ विभूतैः। अथवा अर्थात तत्र वैकल्पिकेन षोडशशूलव्यग्रभुजा त्रिनयना हि नट्वांगी इनड्वांगी अनड्वांगी अनड्वान् भवति वृषभा अरुणांशुकानुलेपनवर्णाभरणा च भगवती इत्येतत्। अत्र भगवती पुंरूपं ध्यायेत् भगवती रूपं ध्यायेत् यद्विहितार्चनवितिरथानुदिनं प्रजपेत् दशायुतमतिभक्तिमान् अयुतं मुनेत् त्रिमधुरार्द्र तरैः तिलतण्डुलैः सदवसान विधौ कैवोक्तपीठमङ्गपीठैः पठ्यताम्। जी सर। अथवा षोडशतोलिव्यग्रभुजात्मिनेनाहीनद्वान्दी अरुणा कुतानुलेपनवर्णात् भगवती ध्येया विहितार्चन विधिरथानुदिनं प्रजपेद्दशायुतमिदं मतिमान् अयुतं पुने श्रीमधुरार्त्र तरैस्त्य तिलतण्डुलैस्तदवाकनाविधौ शैवोक्तपीठाङ्गपदैर्यथावत्कृच्छे च दुर्गन् सकथैर्मुखाद्यै सामाप्तिभिर्दिक्पतिभिर्महेशं तन्तोपचारविदनार्थैका औराभ्यादिपुलनं दिक्संस्थैरष्टभिर्मनोर्वर्णै आराधयेत् मातृधृतु सम्प्रोक्ता प्रयोगविधिरपरा। तो ये मंत्र अत्र भवति रकार अस र क श म र य इति स्मर्तव्यम्। आदौ रकारादीनाम् अग्रे हलन्तं दत्वा र क श म र औ अर्थात् र अर्धरकारः अर्धक्षकारः अर्धमकारः अर्धयकार औकारः तस्य उपरि रेफः तदनन्तरम् उ सानुस्वारः अस्य नाम भवति चिन्तामणि मन्त्रः। तो ऋष्यान्दे ऋषिकश्यपः अस्य रं बीजम् औं शक्तिः अस्य बीजादिकं वर्तते ध्यानम् अस्माभिरधीतम् और अस्य जपः भवति षोडशशूलव्यग्रभुजा। षोडशभुजासु षोडशशूलान् धारयति त्रिनेत्रवती
और शरीरे सर्पादि विभूषिता रक्तवर्णा और वस्त्राभूषणा रक्तभूषण आलिपनाभिः अलङ्कृता भगवती अस्य प्रतिपाद्या वर्तते। अस्य अधिदेवता, अस्य मन्त्रस्य अधिदेवता। तो राकाच इति राकाशमाराय एतान् आहत्य पिण्डीकृत्य अर्धरकार अर्धककार अर्धशकार रकाश अर्धमकार अर्धरकार अर्धवकार अर्धयकार। तो एरम ओंकार उपरि अनुद्वारः तद्भवति चिन्तामणि मंत्रराजः। अस्य चिन्तामणि मंत्रस्य अस्य यन्त्रं भवतु शैवोक्तपीठाङ्गपदैः यथावत् वृक्षे च गुरुनगसैरमुखाद्यैः अष्टदलकमलं विरचय्य तस्य मध्ये चिन्तामणिबीजं प्रथमावरणे अङ्गमन्त्राणि तत्र राकाशा या ॐ इति राकाशा रा या ॐ ये षण्मन्त्राणि एकेभ्यः हृदयशिराशक्तिशिखा कंसनित्रास्त्र इत्यादि अङ्गकल्पना क्रियते। तदनन्तरं मुखाद्यैः तत्र व्रीङ् अत्र वृषभः क्षे क्षेत्रपालः चकारेण चण्डोचण्डः चकारेण किल क्षेत्रपालः चकारेण चण्डेश्वर चण्डोचण्डः चण्डोचण्डमखण्डदुष्टहृदयभ्रूक्षप्तरक्तच्छटा तत्र चण्ड इति भवति। देव्याः यत्र रुद्रस्य निर्माल्ये चण्डस्य अधिकारः भवति तद्वत् देव्याः अग्रे चण्डोचण्डः भवति। तो व्री इत्यनेन अत्र सङ्केतः भवति वृक्षे च गुरुनगसैरमुखाद्ये। व्री वृषभः, क्षे क्षेत्रपालः, चकारः चण्डः, गुः गुहः गुहा अर्थात स्कंदः और नंदी गणेशः और सैन्यपालः सेनापति। एतेभ्यः परिवृतं शिवं ध्यायेत समात्रिभिरधिकपतिभिर्महेशं मात्रगा अकारादिक्षकारान्त मात्रगावि तं यन्त्रं परिवेष्टयेत। तदनन्तरं तं यन्त्रम् अपि आसीत् मातृगाभिः परिवेष्टयेत्। मातृगाभिः तं यन्त्रं परिवेष्ट्य तदनन्तरम् इंद्राग्नि यमुनिरति इत्यादि क्षेत्रपालानां दिग्पतिभिर्महेशं पंचोपचारे दिघनार्चयेत्। गन्धाक्षत पुष्प धूप दीप नैवेद्य मंत्र पुष्पाञ्जलिः इति पंचोपचारैः महेशम् अभ्यर्च्य तदनन्तरं द्वितीय आवरणस्य पूजनं कुर्यात्। और मध्ये ये भवति हाराक्षा यो ये देवपक्षे देवता पक्षे शिवस्य पूजनपक्षे एवं कुर्यात्। यत्र कटशूलधारिणी हावभावललितार्धनारिकां भीषणार्धम अथवा महेश्वरं तत्र अर्धनारीश्वर पक्षे पूजनं भवति। आराभ्यादिज्वलनं सर्वादौ ज्वलनम् अग्निः आप्य ज्वलनवर्णम् आरभ्य रं शं मम रम यम औं तत्र राशाका र य ओम इति मंत्रः न भवति। तत्र राकाशा माराय ओम इति मंत्रः भवति। राशाका माराय अर्थात द्वितीय आवरणे अष्टमात्रका तृतीय आवरणे दिक्पालानाम् अर्चनां क्रियते। ये अर्धनारीश्वर पक्षे और कात् पूर्वं हसलवितं चिन्तामणि मंत्रस्य प्रयोगः। कात् पूर्वं हसलिपि संयुतं जपादौ जप्त्रीणां प्रवरमति केषाञ्चित् मते प्रासाद एव चिन्तामणि जप मंत्रः। प्रासाद मंत्रः कथं जप्यते तत्र हकार सकार क्षकार हासाक्ष म मकार यकार औकार
और ऊपरी रेफः और ओमकार। तो एवं तो क्ष इत्यस्य अग्रे अर्धक्ष इत्यस्य अग्रे मकार इत्यस्य अग्रे यौ यकारः अग्रे औ उपरि रेफः। तो आदौ रेफस्य उच्चारणं भवति, अतएव तो क्षकारस्य अनन्तरं भविष्यति रेफस्य उच्चारणम्। एवं जपेन बहु फलं प्राप्यते। उक्तमन्त्रस्य यदि आदौ रकार इति स्थाने प्रासादमन्त्र होम इति मन्त्रं योजयेत्, होम होम इति होम क्षमरयों होम इति जप्यते चेत् तेन बहु निरोग तत्र निरुजं भवति। नीरुजांश्च मन्त्रः, आवेशादिकमपि नीरुजांश्च मन्त्रः मंशु कुर्यात्, तेन आवेशादिभिः तस्य रुग्णस्य स्वास्थ्यलाभः कारयितुं शक्यते अनेन मन्त्रेण साधितेन। एतत् सर्वं सर्वादौ गुरुणा मन्त्रदीक्षाम् अवाप्य तस्य पुरश्चर्यादि साधनं कृत्वा तदनन्तरं तस्य प्रयोगः क्रियते। शिरसोऽवतरन्निशेषबिम्ब स्थित स्थितमज्भिः वृतमागलत् सुधार्त्रम् अपमृत्युहरं विषज्वरापस्मृतिविभ्रान्तिशिरोर्जापहं च। चकारेण यदि हकार सकार होम इति प्रासाद बीजम नियुज्य हकार सकार ठकार मकार यकार औकार रे उपरि रेफः और ओम इति मंत्रः जप्यते, तेन अनेन मंत्रेण चंद्रमंडलस्य मध्ये स्वर षोडशस्वराणां मध्ये एवं विधं मंत्रं भावयन् अस्य जपेन अकाल मृत्युर्न भवति। विष ज्वर स्मृति भ्रंश विभ्रम और शिरोरोगः नश्यन्ति शिरोरोगाः नश्यन्ति। निजवर्ण विकीर्ण कोण वैश्वानर गेह द्वितीयावृत्त त्रिकोणं विगतस्वरवीतमुत्तमांगे स्मृतमेतत् क्षपयि क्षणात् ग्रहात्। गृहबाधा निवारणाय तत्र रकाशामारा य इति लिखित्वा तदनन्तरं रम इति बीजं लिखित्वा तस्य षट्कोणं विधाय अस्य मन्त्रस्य और यन्त्रस्य वा प्रयोगेन ग्रहबाधा नश्यति। पीडाहरचिन्तामणि यन्त्रम् इति यन्त्रस्य अभिधानं भवति। वह्नेर्बिम्बे वह्निवत् प्रज्वलन्तं न्यस्त्वा बीजं मस्तके ग्रस्तजन्तो ध्यात्वा वेशं कारयेर्बन्धजीवं तज्जप्तं वा सम्यगाघ्राणनेन। तो एनं बीजमन्त्रं जप्त्वा अस्य वह्नेः यद् अग्निमण्डले यद्वा बिम्बे वह्ने बिम्बे रकारे रकारे लिखित्वा यः जनाः भूतादिभिराविष्टाः तस्य पीडितस्य प्रेतादि आवेशानां निस्सारणाय एनं बीजं लिखित्वा और ग्रस्तस्य मूर्धनि संस्था त्रिकोणं लिखित्वा तस्य मध्ये रकारं लिखित्वा तस्य बीजं आविष्टप्रेतादि तत्र एवं तस्य उपरि रकाशाराय ओम यदि वा ग्रह अत्र ग्रहबाधा निवारणार्थं यः मन्त्रः तद्भवति किं हा स ग्रहबाधा निवारणार्थं यद् मन्त्रं भवति राकाशामाराय इति लिखित्वा व्याधिग्रस्तस्य शिरसि स येन ग्रस्तः स प्रेतः स्वयं आत्मनः वृत्तान्तं ज्ञापयति और सः अन्येभ्यः यः पीडितः तद्विषयेपि ज्ञापयति यत् अहम् एनं कथं बाधां करोमि, किमर्थं बाधां करोमि, अनेन मम किमपकृतम् और अन्येन अहं कः कीदृशः इति आत्मा सप्रेतः आत्मना वृत्तान्तं ज्ञात्वा और अस्य मन्त्रोपासकस्य किम् आज्ञया तं विहाय सप्रेतः अपगच्छति। यद्वा वैकल्पिकेन रम बीजं जपन् तुपहरिया इति बन्धुजीव इति नाम पुष्पं भवति तं जिघ्रापयेत् तेनापि स आवेशः अपगच्छति। और विभिन्न प्रयोगेषु अस्य मन्त्रस्य भिन्न भिन्न कीदृशं ध्यानं भवति मारण मोहन वश्य इत्यादिषु
तत् श्वः अध्येष्यामः। ओम स्फटिकरजत ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने नमो नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्मा परमार्थावभासिने। नारायण। परमते संपदा ओम नमो नमः। नमो नारायण। ते काय ये रजबी आने ये भी है ये क्या